अग्निदेवता वातो देवता सूर्यो देवता चन्द्रमा देवता वसवो देवता रुद्रा देवता विद्या देवता मरुतो देवता विश्वे देवा देवता बृहस्पति देवतेन्द्रो देवता वरुणो देवता ॐ सत्योजात पठवामि सत्योजाताय वे नमो नमः भवे भवे अति भवते मा भवद्भवाय नमः वामदेवाय नमः ज्येष्ठाय नमः श्रेष्ठाय नमः रुद्राय नमः कालाय नमः फलविकरणाय नमः फलविकरणाय नमः फलपटमनाय नमः सर्वभूतरमणाय नमः मनोन्मयाय नमः अघोरभ्यो घोरघोरतरभ्यः सर्वभ्यः सर्वभ्यो नमस्ते अस्तु रुद्रभ्यः तद्भुतराय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानतरविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्मा